नमस्काराः सुधीयः सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे शमेषां भवतां स्वागतम् अस्ति। अद्य सप्तसप्तत्यधिकशततमः पाठः प्रारभ्यते। विगते पाठे श्रिय सेवायाम् इति धातुपर्यन्तं रूपाणि निगदितानि। श्रीधातोः रूपाणि निगदितानि। तस्य कश्चन प्रयोगः स्मर्यते भवद्भिः। कस्मिंश्चित् प्रयोगे रूपं उदाहृतं भवेत्। नहीं, सर्वे गुणा कांचन आश्रयन्ति आश्रयन्ति यांग पूर्वकस्य श्रीधातोः प्रयोगः। संपूर्णं पद्यं किमस्ति? यस्यास्ति वित्तं स नरः कुलीनः स पंडितः स श्रुतवान् गुणज्ञः स एव वक्ता स च दर्शनीयः सर्वे गुणाः काञ्चनमाश्रयन्ति। आश्रयन्ति इति प्रयोगो वर्तते। श्रीधातोः परस्मैपदे लटि लकारे प्रथम पुरुष बहुवचने श्रयन्ति इति रूपं, तथा आंग इति उपसर्गयोगे आश्रयन्ति। श्रावयतु गोपीगीतं जन्मना व्रजः श्रयत इंदिरा शश्वदत्रयी दयितदृश्यतां दिक्षुतावकाश त्वयि धृता सवस् त्वां विचिन्वते। तत्र आत्मनेपदे प्रयोगो वर्तते। श्रयते श्रयते इंदिरा शश्वत एकारस्य अयादेशे यकार लोपे श्रयत इंदिरा। यलोपस्य असिद्धत्वात् गुणो न भवति। यद्यपि अयं श्रीधातुः सेट् वर्तते, तथापि कित्सु बलाद्यार्थधातुकेषु इडागमो न भवति। तत्र निषेधो जायते। केन सूत्रेण भवति निषेधः? श्रीधातोः परस्य कितः बलाद्यार्थधातुकस्य इण निषेधो भवति। क्तौ प्रत्यये क्तवतु प्रत्यये अक्त्वा प्रत्यये एतादृशेषु प्रत्ययेषु इडागमो न भवति। तेन श्रीधातोः क्तौ प्रत्यये किं रूपं भवति? श्रितः। क्तवतु प्रत्यये श्रितवान्, त्वा प्रत्यये श्रित्वा। कृष्णं श्रितः कृष्णश्रितः। श्रितकमलाकुचमण्डल धृतकुण्डलये कलितललितवनमाल जय जय देव हरि। श्रित इति प्रयोगो वर्तते। तत्र गीतगोविन्दस्य तत्र इडागम निषेधः कथं जातः? वदन्तु सूत्रम्। श्रीकः किति श्रियः एकाचः उगन्ताच्च परयोः गित्कितोः इण न। उगन्त धातुः भूधातुः सेट् वर्तते, परन्तु क्तौ प्रत्यये भूतः इडागम निषेधः। भूतवान् भूत्वा तथैव श्रीधातुरपि
स्वेट वर्तते किंतु कीति श्रीका कीति इति सूत्रेण इण निषेधो जायते अतएव श्रितः प्रयोगो भवति। रोगा न शेषा न पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता याश्रयतां प्रयान्ति। आश्रिताः आश्रितानाम् अंग पूर्वकः श्रित शब्दः अस्मादेव धातोः आश्रय शब्दः श्री धातोः अचिश्रयः आङि आश्रयः संश्रयः प्रश्रयः एवं प्रयोगाः भवन्ति। येषां धातूनां प्रयोग बाहुल्यं दृश्यते तेषां प्रयोगाः अपि स्थाने स्थाने संस्मरणीयाः। अग्रे धातुरस्ति भृञ भरणे। भरणे पोषणे अर्थे भृञ धातुः वर्तते। अग्रे भ्रूभृञ धारण पोषणयोः जुहोत्यादिगणे आगमिष्यति तस्य बिभर्ति इति रूपं भवति। तामेकतस्तव गुरुः प्रबिभर्त्य निद्रस्तस्याः भवान् अपरधुर्य पदावलंबी। बिभर्ति अयं बहुवादिकः शब्दीकरणः ङित्वात् उभयपदी। अयं धातुः अनिट वर्तते। ऋकारान्तः अस्ति ह्रस्वऋकारान्ताः धातवः अनिटो भवन्ति दीर्घ ऋकारान्ताः शेटो भवन्ति ऊद्रीदन्तैर् बिना। ह्रस्वऋकारान्ताः ये धातवः से ते सर्वेपि अनिटः एव सन्ति। ब्रिंग ब्रियौ विहाय ब्रिंग ब्रिंभ्यां च बिना इति उक्तम्। ब्रिंग धातुः आत्मनेपदी ब्रिय धातुः उभयपदी। इमौ धातु ह्रस्व ऋकारान्तौ सन्तौ अपि सेटौ वर्तेते। अन्ये सर्वे ह्रस्व ऋकारान्ताः अनिटो भवन्ति। इत्वात् उभयपदी अस्ति तर्हि अस्य धातोः रूपाणि वक्तव्यानि। लटि परस्मैपदे भरति भरतः भरन्ति भरसि भरतः भरथ भरामि भरावः भरामः। भरतः प्रजाः भरति। आत्मनेपदे भरते भरेते भरन्ते भरसे भरेथे भरध्वे भरे भरावहे भरामहे। लिटि लकारे परस्मैपदे प्रथम पुरुषैक वचने णलि नलो णित्वात् धातोः ऋकारस्य अचोयनिति इति वृद्धौ रपरत्वे बभार इति रूपम्। द्विवचने बहुवचने च त्रिषु अपि पुरुषेषु असंयोगाल् लिट्कित् इति कित्वात् किङ्ति च इति गुणनिषेधे ऋकारस्य यण् भवति। एवं च रूपाणि भवन्ति बभार बभ्रतु बभ्रु बभर्थ बभ्रतु बभ्र बभार बभर बभ्रिव बभ्रडिम। अत्र क्रादिनियमात् अपि इडागमो न भवति यतो हि क्रादिषु अयं भ्री धातुः आगतः। क्री श्री भ्री व्री स्तु द्रु श्रु श्रु तेभ्यः धातुभ्यः लिटि इडागमो न भवति। तेन मध्यम पुरुषैक वचने थलि एकमेव रूपं किं बभर्थ। एवमेव
उत्तम पुरुष द्विवचने उत्तम पुरुष बहुवचने अपि इडागमो न भवति। इडागमाभावात् बभ्रिव बभ्रिम इति इडरहितं रूपं भवति। परस्मैपदे रूपाणि युक्तानि आत्मनेपदे अपि तथैव। थासः आदेशः यः से द्वे वहे महे एतेषाम् इडागमो न भवति। अतः रूपाणि भवन्ति बभ्रे बभ्राते बभ्रीरे बभ्रिसे बभ्राते बभ्रिढ्वे। अत्र नित्यं ढत्वम् इणः ऋकारात् परस्य द्वे इत्यस्य। बभ्रे बभ्रिडि बहे बभ्रिडि महे। अत्र ग्रन्थे लटः एकं रूपं भरति इति परस्मैपदे दत्तं। लिटः बभार बभ्रतुः इति परस्मैपदे रूपद्वयम् उदाहृतं। बभर्थ इति इत्यपि तृतीयं रूपं। बभ्रिब इति चतुर्थं। परस्मैपदे चत्वारि रूपाणि उदाहृतानि। बभार इत्यत्र वृद्धिं दर्शयितुं, बभ्रतुः इत्यत्र गुणाभावं यणं दर्शयितुं, बभर्थ इत्यत्र इडभावं दर्शयितुं, बभ्रिव इत्यत्रापि इडभावं दर्शयितुम्। एवमेव आत्मनेपदे अपि इडागम निषेधात् मध्यम पुरुषैकवचने बभ्रिषे इति इडागमाभावं दर्शयितुम् एकं रूपम् उदाहृतम्। अन्यानि रूपाणि अस्माभिः निगदितानि एव। लुटि परस्मैपदे भर्ता भर्तारौ भर्तारः भर्तासि भर्तास्थः भर्तास्थ भर्तास्मि भर्तास्मः भर्तास्मः। आत्मनेपदे भर्ता भर्तारौ भर्तारः भर्तासे भर्तासाते भर्ताद्वे भर्ताहे भर्तास्महे भर्तास्महे। लृटि एकाच उपदेशेनुदात्तात् इति स्य प्रत्ययस्य इडागम निषेधे प्राप्ते तत्र इडागमं विधातुं सूत्रम् उपन्यस्यते। ऋडिद्धनोः स्ये। सूत्रे पदद्वयं ऋडिद्धनोः ऋच्च हंच इति ऋडिद्धनौ तयोः ऋडिद्धनोः। षष्ठी द्विवचनं वर्तते। ऋडित् अर्थात ऋडिकारान्तो यो धातुः। हन् हन् हिंसागत्योः इति अदादिगणे पठितो यो धातुः। आभ्यां धातुभ्यां यद्यपि ऋडिकारान्ताः अनेके सन्ति परन्तु ऋत् इति एकेन शब्देन ते सर्वेपि संगृहीताः। अतः ऋत् शब्देन एकः हन् शब्देन द्वितीयः द्वौ धातु गृहीतौ अतएव द्विवचनं वर्तते। ऋतः धातोः हन्तेश्च धातोः अर्थात आभ्यां धातुभ्यां परस्य स्यस्य स्ये इत्यत्र या सप्तमी सा षष्ठ्यर्थे बोध्या। सूत्रे स्ये इति वर्तते तस्य अर्थः कृतः अस्ति स्यस्य। कथं? सूत्रे या सप्तमी सा षष्ठ्यर्थे वर्तते। अतः सूत्रस्य अर्थो जातः ऋडिकारात् धातोः परस्य हन्तेश्च धातोः परस्य स्यस्य इडागमो भवति निषेधं बाधित्वा। परस्मैपदे अपि भवति आत्मनेपदे अपि भवति। इट् इति पदम् अनुवृत्तम् अस्ति अस्मिन् सूत्रे आर्धातुकस्य बलादेः इति सूत्रात् तेन अयम् अर्थो जायते। तेन स्यस्य अनेन सूत्रेण इडागमे धातोः ऋडिकारस्य सार्वधातुकार्धातुकयोः इति गुणे रपरत्वे इकारात् परस्य
स्य प्रत्ययावयव सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशे रूपाणि भवन्ति परस्मैपदे भरिष्यति भरिष्यतः भरिष्यन्ति भरिष्यसि भरिष्यतः भरिष्यतः भरिष्यामि भरिष्यावः भरिष्यामः। आत्मनेपदे भरिष्यते भरिष्येते भरिष्यन्ते भरिष्यसे भरिष्येते भरिष्यद्वे भरिष्ये भरिष्यावहे भरिष्यामहे। एवं अन्येषाम् अपि ऋडिकारान्तानां रूपाणि ऊह्यानि यथा क्रि धातोः करिष्यति करिष्यतः करिष्यन्ति करिष्यसे करिष्येते करिष्यद्वे ह्री धातोः हरिष्यति स्मृ धातोः स्मरिष्यति स्मरिष्यति त्वां न स बोधितोऽपि सन् कथां प्रमत्तः प्रथमं कृतामिव। स्मरिष्यति स्मृ धातुः ह्रस्वरिकारान्तो वर्तते तत्रापि स्यस्य इदागमो भवति। अन्यथा धातुस्तु अनिट् वर्तते स्मर्ता इति रूपं भवति लुटि। लिटि रूपाणि युक्तानि ततः अग्रे लोटि परस्मैपदे भरतु भरतात् भरतां भरन्तु भर भरतात् भरतं भरत भराणि भराव भराम। रेफात् परस्य अड् व्यवहितस्य नकारस्य अट्कुपाङ्नुं व्यवायपि इति णत्वं भवति। आत्मनेपदे भरतां भरेतां भरन्तां भरस्व भरेथां भरध्वं भरै भरावहै भरामहै। लङि परस्मैपदे अभरत अभरतां अभरन् अभरः अभरतं अभरत अभरम अभराव अभराम। आत्मनेपदे अभरत अभरेतां अभरन्त अभरथाः अभरेथां अभरध्वं अभरे अभरावहि अभरामहि। अग्रे विधिलिंगी परस्मैपदे भरेत भरेतां भरेयुः भरे भरेतं भरेत भरेयं भरेव भरेम। आत्मनेपदे भरेत भरेयातां भरेरन् भरेथाः भरेयाथां भरेध्वं भरेय भरेवहि भरेमहि। ततः आशीर्लिंगी आशीर्लिंगी भ्री धातोः लिंगी लकारे आशीषी लिंग लोटौ परस्मैपदे लिंगः स्थाने प्रथम पुरुषैक वचने तिबादेशे भ्री ति ते इकारस्य इतश्च इति लोपे भ्रीत आशीर्लिंगी लिंगादेशस्य आर्धातुक संज्ञा वर्तते तेन सूत्रेण आशीर्लिंगी लादेशस्य आर्धातुक संज्ञा वर्तते नु सूत्रं किमस्ति लिंगाशिषि आशिषि लिंगस्तिंग आर्धधातुक संज्ञा स्यात् आर्धधातुकत्वात् शप विकरणः न भवति अपितु यासुट् परस्मैपदेषु धात्तो ङिच्च इति यासुडागमो भवति स च किदाशिषि इति कित् भवति। यासुटः कित्वात् धातोः ऋडिकारस्य प्राप्तस्य गुणस्य किङिति च इति निषेधो भवति। गुणाभावे रूपं किमस्ति भृडि या त यासुटः सकारस्य सुडागमस्य सकारस्य सकारद्वयस्यापि लोपो भवति स्कोः संयोगाद्योरन्ते च इति संयोगादित्वात्। किं रूपम् अवशिष्टं व्री या त। अत्र ऋडिकारस्य रिङ् इति आदेशं विधातुं सूत्रं निर्दिश्यते। किं सूत्रमस्ति
रिंग शयग लिंगशु पदद्वयं वर्तते। रिंग इति प्रथमैकवचनान्तं विधिः अस्ति, आदेशः अस्ति रिंग। शयग लिंगशु इति सप्तमी बहुवचनान्तं षश्च यक्च लिंगच इति शयग लिंगः तेषु शयग लिंगशु। शयग लिंगशु इत्यस्य अर्थः कृतः शे यकी यादौ आर्धातुके लिंगी च। तो यादौ आर्धातुके इति आगतम अनुवृत्तम कुतः अयं यी किंगति इति सूत्रात् यी इति सप्तम्यन्तम अनुवृत्तम तच्च यी इति विशेषणं वर्तते कस्य लिंगः शस्य न कस्मात् तस्य यादित्वा संभवात् शः विकरणः यः अस्ति तो दादिभ्यः शः इति सूत्रेण विहितः तत्र अनुबन्धलोपे अकारः अवशिष्यते सः तु यकारादिः न संभवति। तथैव यी इति यक् इत्यस्य विशेषणं नास्ति कुतः अव्यभिचारात्। यक् तु यकारादिः एव अस्ति। यदि यकारादिः अपि स्यात् यकारादि भिन्नः अपि स्यात् तर्हि यकारादि भिन्नस्य व्यावृत्त्यर्थं यी इति विशेषणं तत्र दीयेत। परन्तु यक् यकारादि भिन्नः अस्ति उपलभ्यते कुत्रापि नहीं। यक् तु यकारादिः एव अस्ति अतः तस्यापि विशेषणं नास्ति। तर्हि कस्य अस्ति लिंगः यकारादौ लिंगी वर्णवाचितया सप्तम्यन्ततया तस्मिन् विशेषणे तदादि विधिर्भवति यादौ लिंगी स च यादिः लिंग आर्धधातुकः ग्राह्यः न तु सार्वधातुकः कुतः अकृत सार्वधातुकयोः इत्यनुवृत्तेः तत्र कृतः संभवो नास्ति अन्वयः अपितु असार्वधातुकस्य अन्वयः। कृच्च सार्वधातुकं च इति कृत सार्वधातुके न कृत सार्वधातुके इति अकृत सार्वधातुके तयोः अकृत सार्वधातुकयोः इति वर्तते। तत्र कृतः इत्यस्य सम्बन्धः अत्र न भवितुम् अर्हति। तस्मात् अवशिष्टं किम् असार्वधातुकम् असार्वधातुकम् अर्थात् सार्वधातुक भिन्नं किं भवति आर्धधातुकम्। अतः अर्थो जातः आर्धधातुके लिंगि यकारादौ आर्धधातुके लिंगि सः लिङ्गः अस्ति आशीर्लिंग अस्ति परस्मैपदे यासुडागमेन यकारादित्वं लिंगाशिषि इति आर्धधातुकत्वं। तादृशे लिंगि परतः किं भवति ऋडितो रिंगादेशः स्यात्। ऋडितः इति पदं कुतः आगतम् रींग ऋडितः इति सूत्रं पूर्वं वर्तते तस्मात् ऋडितः इति पदम् अनुवृत्तं। ऋडितः अर्थात् ऋडिकारस्य ह्रस्वस्य स्थाने रिंग आदेशो भवति। रिंगी नकारः अनुबन्धः लुप्यते रि इति अवशिष्यते। रूपमस्ति अत्र भ्री या त तत्र यकारादिः आर्धधातुकः वर्तते या त तस्मिन् परतः ऋडिकारः वर्तते भ्री इत्यत्र ऋडिकारः अङ्गावयवः तस्य स्थाने रिंग शयग लिंगशु इति सूत्रेण रिंगादेशो भवति। ङित्वात् ऋडिकारस्यैव भवति अन्त्यस्य ऋडिकारस्य स्थाने रिंगादेशे कृते किं रूपं जातं भ्री या त। इदानीं भ्री इत्यत्र यः इकारः
रिङ्गः इकारः स ह्रस्वः वर्तते, तस्य ह्रस्वस्य इकारस्य अकृत् सार्वधातुकयोः दीर्घः इत्यनेन दीर्घः स्यात् इति आशंकितुं शक्यते। तस्याः आशंकायाः निवारणार्थं ग्रन्थकृता उच्यते। रीङि प्रकृते रिङ् विधि सामर्थ्यात् दीर्घो न। भ्रियात् इत्यत्र इकारस्य स्थाने अकृत् सार्वधातुकयोर् दीर्घ इति सूत्रेण दीर्घादेशो न भवति। यदि दीर्घादेशः अभीष्टः अभविष्यात् तर्हि रिङ्गादेशः कथम् अकरिष्यत्? रीङ् तु प्रकृतः अस्ति एव। रीङ् ऋडितः इति सूत्रात् ऋतः इत्यनुवृत्तम्। तस्मात् सूत्रात् रीङ् इति पदम् अपि अनुवर्तनीयं स्यात्। तदनुवृत्त्या दीर्घः रीङ् इत्येव आदेशो विधीयेत। तेन भ्रीयात् इति रूपं सिद्धं भवेत्। किन्तु तत् अकृत्वा रीङः अनुवृत्तिम् अकृत्वा आदेशान्तरं यद् विहितं रिङ् इति ह्रस्वेकारान्तं, तेन इदं ज्ञाप्यते यत् अत्र इकारस्य दीर्घो न भवति। रिङि प्रकृते रिङ् विधि सामर्थ्यात् दीर्घो न भवति। अतः भ्रियात् इत्येव रूपं साधु सिद्ध्यति। तेन रूपाणि भवन्ति भ्रियात्, भ्रियास्तां, भ्रियासु, भ्रियाः, भ्रियास्तं, भ्रियास्त, भ्रियासं, भ्रियास्व, भ्रियास्म इति। एतानि रूपाणि परस्मैपदे उक्तानि। अग्रे आत्मनेपदे अपि रूपाणि वक्तव्यानि। तानि रूपाणि साधयितुम् अत्र अग्रे ग्रन्थे सूत्रम् अपि उपन्यस्तम् अस्ति। तद् व्याख्याने समयः अपेक्षितो भविष्यति। भवद्भिः निर्देशः क्रियते, संकेतः क्रियते पाठविरामार्थम्। अतः अत्रैव भवतु पाठविरामः। आशीर्लिङ्गि आत्मनेपदरूपाणि अग्रिमे पाठे वक्ष्यन्ते। ओम शांति शांति शांति।